मधुद्योरस्तनस्थिता मधुमान् नामनस्पतिर्मधुमान् समाधीर्गावो भवन्तु नः अधुनात्मपयामि मधुवातार्दायितमधुत्तरिन्दहिंसरः माधीरेण सन्तोषधीः मधुमुत्तमतोषमधुमत्ताद्वदीतः मधुद्योरस्तनस्थिता मधुमान् नामनस्पतिर्मधुमान् माधीर्गावो भवन्तु नः श्रीसिद्धलक्ष्मी गणपतये नमः मधुना स्मपयामि पंचदारी बन ओम स्वादुष्पदिव्याय वंदने स्वादेन्द्राय भवे स्वादिमित्राय वरुणाय वायवे बृहस्पतये मधुमागुम्मदार्थः शर्करा भवन्तः शर्कराणागं शर्करत्वं मुद्रो वै शर्कराः पशुरग्निर्यच्छर्कराभिरग्निं परिमिनोति वज्रेणेवास्मै पशवः परिगृहीता तस्मै यानस्थे यसो नोपहर्ते त्रिसप्ताभिस्तशुकामस्य शर्करेण स्नपयामि या फलनीर्या फला पुष्पायाश पुष्पिणीः చెంబెం ఖాళీ లేదా या फलनीर्या फला पुष्पायाश पुष्पिणीः बृहस्पति प्रसूता स्थानामुञ्चन्त्वगुंहसः ओम या फलनीर्या फला पुष्पायाश पुष्पिणीः बृहस्पति प्रसूता स्थानामुञ्चन्त्वगुंहसः फलोदकेन स्नपयामि ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्त्रवोतैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यां ते नमः या तैष शिवतमा शिवं बभूव ते धनुः शिवाश्रया यादवतया नारद्रया या ते रुद्रशिवाकनोर्घोरापावकाशिनी तया नस्तनुभाषन्तमया गिरिशन्तापिचाकशीः यामशङ्गिरिशन्तहस्तैव भर्ष्यस्तवे शिवाङ्गिरित्रदाङ्गुरमाहिगुंसेः पुरुषं जगतो शिवेन वचसात्पा गिरिशाच्छावदामसि यथा नः सर्वमिद्जगदयष्मगं समनासत् अद्यवतदधिवक्ता प्रथमो दैव्योऽभिषको अहेगुश्च सर्वा आन्यमहिं सर्वा आश्रयातु धान्यः असौ यस्ताम्रो अरुणोत बभ्रुस्वमङ्गलः ये जयमागुं रुद्राभितो दिक्षश्रुताः सहस्रशो वैशाखं पेडयेमहे असव्यो सर्पधनिलग्रीवो विलोहितः उतैनं गोपा अदर्शन्नदर्शन्नदहार्यः उतैनं विश्वाभूतानि सदृष्ट्वा मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीठसे अथो ये अस्ति तत्पानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनस्मुभयरार्तिनोद्यां यास्तते हस्तैकवस्त्राता भगवोत अपतत्यधनस्तं सहस्राक्षसिते सिधे निशीर्यशल्याना मुखा सुवर्णसमना भव विद्यन्धनः कपर्दिना विशल्यो बाणभागं अनेशन्नस्येष वा आभुरस्य निषङ्गतिः याते हेतुर्मेढस्तमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमस्मिया परिभुजा नमस्ते अस्त्वायुधाय अनागताय धर्ष्णवे उभाभ्यां तते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतुरस्मान् वृणक्ति विश्वतः अधो यैषधिस्तवारे अस्मन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकाग्निकालाय పసుపు కలపండి ఒక బకెట్లో మన కవర్లో కూడా ఉంటుంది పసుపు ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्यादिशान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिशीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतने पुष्पाणां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूतायाः हन्त्याय वनानां पतये नमो नमो रोहिताय स्तुपतये वृक्षाणां पतये नमो नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दगते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्पनां पतये नमः नमः सहमानाय निव्याधिना आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परवञ्चते सायुनां पतये नमो नमो चेर्वे परिचरायारण्याणां पतये नमो नमः श्रीकाविभ्यो दिघागं तद्भ्योमुष्णतां पतये नमो नमो सुमद्भ्यो नक्तञ्जरद्भ्यः प्रहृन्तानां पतये नमो नमो उष्णीषणे गिरिधराय कुलञ्चानां पतये नमो नमः इषमद्भ्यो धन्वाविद्भ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आगच्छद्भ्यो विद्गद्भ्यश्च वो नमो नमो नमस्यद्भ्यो विद्गद्भ्यश्च वो नमो नमः आसीनेभ्यश्च गानेभ्यश्च वो नमो नमः सुबद्भ्यो
जाग्रद्भ्यश्चवो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्चवो नमो नमः सभाभ्यः सभापतिभ्यश्चवो नमो नमो श्वेभ्यो श्रुतिभ्यश्चवो नमः नमः आव्याधिनीभ्यो विविध्यन्तेभ्यश्चवो नमो नमो गणाभ्यस्त्रिगुंहतीभ्यश्च ओ नमो नमो गृत्सेभ्यो गृत्सवतिभ्यश्चवो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्चवो नमो नमो गणेभ्यो गणपतिभ्यश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमो महद्भ्यः शुल्लकेभ्यश्चवो नमो नमो रथिभ्यो रथेभ्यश्चवो नमो नमो रथेभ्यो रथपतिभ्यश्चवो नमो नमः सेनाभ्यः नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च ओ नमो नमस्तक्षभ्यो रथकारेभ्यश्चवो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्चवो नमो नमः ईशकृद्भ्यो धन्वकृद्भ्यश्च ओ नमो नमो मृगैभ्यः शनिभ्यश्चवो नमो नमः स्वभ्यः स्वपतिभ्यश्च ओ नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विष्टाय च नमो मीढिष्टमाय तेषमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वृषीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः अशवे च अजराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्ध्वाय च शून्याय च नमः स्रोतस्याय च दीप्याय च नमो नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च प्रजाय च नमो मध्यमाय च प्रगल्भाय च नमो धन्याय च बुद्धियाय च नमः सौभ्याय च प्रसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो हन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः अश्रेणाय चाशरधाय च नमः शूराय च वहिन्दते च नमो वर्षणे च वरोधने च नमो बिल्मने च कवचने च नमः श्रुताय च शिल्पसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च बकेट इच्छेण्ण दृष्णवे च पुनर्षाय च नमो दूताय च प्रहिताय च नमो संगणे च श्रुताय च मावल नीళ్ళు ఇవ్వండి నాకు 4 సంబు दृष्णवे च पुनर्षाय च नमो दूताय च प्रहिताय च नमो संगणे च धमते च नमस्ते स्ने सवे च इथने च नमः स्वायुधाय च धन्वने च नमस्तुत्याय च पद्याय च नमः काट्याय च नीताय च सूर्याय च रस्याय च नमो आद्याय च वसन्ताय च कूट्याय च अर्च्याय च नमो वर्षाय च नमो मेघ्याय च विद्युत्याय च नमो निभ्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हर ओम हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च ऋणाय च नमः शंगाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवत्राय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाद्याय च नमः शस्त्राय च फेण्याय च नमः कत्याय च प्रवाह्याय च नमः हिरण्याय च प्रबद्धाय च नमः किंश्राय च क्षीणाय च नमः कपर्दिने च कुलस्तये च नमो गोष्ठाय च गृह्याय च नमः स्तल्पाय च गेत्याय च नमः काट्याय च गह्रेष्ठाय च नमः हृदयाय च यष्टाय च नमः पाकं सव्याय च दस्याय च नमः शिष्याय च हृत्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः फर्ण्याय च वर्णशेत्याय च नमो उपक्रमाणाय च भिघ्नते च नमः क्षिरे च प्रक्षिरे च नमो वक्किरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो सिंहवत्केभ्यो नमः निर्हतेभ्यो नमामि वत्केभ्यः द्रापेन्धस्पते दरिद्रं दूरणोहिता దూరంగా ఉండాలి ద్రాపేంధస్పతే దరిద్రం నీలలోహిత येषां पुरुषाणां येषां पशूनां मा भेर्मा रोमो नामवतु यातेर्द्र वट्टिवेళ్ళు ఇటువంటి వట్టివేళ్ళు यातेर्द्रशवातनो घोरापापकारि सनवासन्तमयागिरिसन्तापिचाकशीः यामिशङ्गिरिसन्तः स्तवे भृशस्तवे शिवाङ्गिरित्रवाङ्गुरुमाहिगुं सेः पुरुषं जगतो शिवेन वचसात् पागिरिसाच्छावदानसि यथा नः सर्वमिद्यगदश्मगं स्मनासत् अध्यवतु तद्भक्ता प्रथमो दैव्योऽभिषकु अहिगुष्ठ सर्वा अन्यं हैन् सर्वा आश्रयात् धान्यः असौ यस्ताम्रो अर्णव तव भृस्समङ्गलः ये जयमागं रुद्राभितो दीक्षश्रुता सहस्र स्ववैशाखं हेडयेमहे असव्याव सर्पनिलग्रीभविलोहितः उतैनं गोपादृशन्नतसन्नतहार्यः उतैनं विश्वावसानि सदृष्टामृजातिनः नमो श्रीलग्रिवाय सहस्राक्षाय मनसे अथो ये सदत्तानहन्तेभ्यो नमः समीचधन्वनसमभयरात्मयोज्यां याश्वतयहस्तैषवः पराता भगवता अवतत्यधरस्तगन्धास्राक्षन्त्रे शुभे निशीर्यशल्यानां मुखाशवनसमनाभवा विद्यन्धकप्रकनांशल्यो बाणवागुंता अनेशन्नस्येषवाभुरस्सनि सङ्गतिः ज्ञाते हेतुर्मीढुष्टमहस्ते विभूवतैथनोः तयास्मान् विश्वदश्मयक्ष्मया परिभुजा नमस्ते अस्त्वाय धायनादताय धृष्णवे उभाभ्यां तदय नमो बाहुभ्यां तदखन्मने